अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। बिहारराज्ये अद्य प्रभृति पुनरपि एनडीए इत्येतत् दलीय संयुति प्रशासनम् आहत्य दशमवारं मुख्यमन्त्रिपदसम्बद्धं शपथं स्वीकुर्यात् नीतीशकुमारः। केचन नवाः केचन च पुरातनाः नेतारः तावत् नीतीश नेतृत्वयुते मन्त्रिमण्डले भवेयुः सम्मिलिताः। अद्य पूर्वाह्णे 11:30 पटनानगरस्य गान्धीमैदान इत्यत्र समायोजितः स्यात् शपथग्रहणसमारोहः। प्रधानमन्त्री नरेन्द्र मोदी, राजनाथ सिंहः, अमित शाहः अथ अनेकराज्यानां मुख्यमन्त्रिणः अन्ये च केन्द्रीयमन्त्रिणः अत्र समारोहे भवेयुः सम्मिलिताः। प्रेसिडेन्शियल रेफरेन्स इत्येतस्यां संवैधानिकप्रक्रियायाम् उच्चतमन्यायालयस्य निर्णयः अद्य राष्ट्रपतिराज्यपालार्थं विधेयकेषु स्वीकृतिसम्बद्धां समयसीमां सुनिश्चेतुं संविधानपीठं श्रावयेत्। निर्णयम् अद्य। पश्चिमबङ्गालराज्यस्य 30% संख्याकाः मतदातारः राज्यगतकार्यपालकाधिकारिसूचितः सन्ति अदृश्याः। निर्वाचनायोगेन प्रकटिता चिन्ता। भाजपा इत्येतस्य दलस्य आरोपः देशविरोध्यभियानं प्रचालयति वस्तुतः ममता प्रशासनम् इति। अपि च अद्य प्रभृति समारभते गोवाराज्ये भारतीयान्ताराष्ट्रियचलच्चित्रमहोत्सवः। भारतं समेत्य विश्वस्य अनेकश्रेष्ठचलच्चित्राणां भवेत् अत्र प्रदर्शनम्। रजनीकान्तस्य तत्र भवेत् विशेषतः सम्माननम्। साम्प्रतं वार्ताः विस्तृतीकृताः। ह्यः प्रधानमन्त्री नरेन्द्र मोदी आन्ध्रप्रदेशस्य पुट्टापर्थी इत्यत्र सत्यसाई बाबा इत्येतस्य जन्मजयन्ती शताब्दी समारोहे सम्मिलितः अभवत्। तत्र हि प्रधानमन्त्रिणा स्मारकनाणकस्य अथ प्रेषचिटिकायाः अपि प्रकाशनं विहितम्। तत्र तेन सत्यसाई बाबा इत्येतस्य विचाराः, तेषाम् उपदेशाः च प्रेमशान्तिसेवानां मार्गभूताः प्रतिपादिताः। Baba placed seva at the very heart of human life. He often said, love all, serve all. For him, seva was love in action. His institutions in education, healthcare, rural development, and many such areas stand as living proof of this philosophy. They show spirituality and service are not separate, but different expressions of the same truth. अत्र 20,000 बालिकाभ्यः सुकन्या समृद्धि योजनायाः युगपत् लोकार्पणमपि जातम्। प्रधानमन्त्री मोदी बालिकाभ्यः सुकन्या समृद्धि योजनायाः पत्राणि समर्पितवान्। अवधातव्यमस्ति यत् अल्पवयोमितानां बालिकानां समग्र विकासार्थं सुकन्या समृद्धि योजनायाः सर्वतः प्रशंसा भवति। तावत् तत्र प्रधानमन्त्री इतोपि उक्तवान् यत् प्रवर्तमानं प्रशासनमपि सत्यसाई बाबा इत्यस्य वैचारिकसिद्धान्तपथे अग्रे संसरद् देशे सामाजिकन्यायशक्तीकरणाद्यर्थं सततं कार्यं निष्पादयति इति। साईं बाबा ने अध्यात्म का उपयोग समाज और जन कल्याण के लिए किया। उन्होंने इसे निष्काम सेवा, चरित्र निर्माण और मूल्य आधारित शिक्षा से जोड़ा। उन्होंने किसी मत या सिद्धांत पर अपनी शक्ति नहीं लगाई। उन्होंने गरीबों की सहायता की और उनके दुखों को दूर करने के लिए कार्य किया।
प्रधानमंत्री नरेंद्र मोदी ह्यः एव तमिलनाडु राज्यस्य कोयम्बटूर नगरे दक्षिण भारत प्राकृतिक कृषि शिखर सम्मेलनस्य अथ सम्बद्धायाः प्रदर्शन्याः अन्यस्याः अपि उद्घाटनं कृतवान्। त्रिदिवसात्मकस्य एतस्य शिखर सम्मेलनस्य उद्देश्यं पर्यावरणानुकूलानां रसायनमुक्तकृषिपद्धतीनां सर्वथा संवर्धनमस्ति। एतेन सहैव भारते कृषिजगतः भविष्यार्थं व्यावहारिकार्थिकरूपेण स्थायी प्रारूपार्थम् इतोपि गतिप्रदानम् इत्यपि एतस्य सम्मेलनस्य प्रयोजनभूतम्। तावत् समारोहे प्रधानमन्त्रिणा कथितं यत् प्राकृतिक कृषिगतः विचारः पूर्णतः भारतीयः, अथ एतस्य विचारस्य तावत् अधिकाधिकप्रयोगः अधुना भवेत् इति। नेचुरल खेती हमें क्लाइमेट चेंज, मौसम में हो रहे बदलाव का सामना करने में मदद करती है। ये हमारी मिट्टी की सेहत को स्वस्थ रख सकती है और इससे लोगों को नुकसान करने वाले केमिकल से भी बचाया जा सकता है। आज का ये आयोजन इसी दिशा में एक बहुत बड़ी भूमिका निभाने जा रहा है। नेचुरल फार्मिंग के साथ हम अगर श्री अन्न, मिलेट्स की पैदावार जोड़ते हैं तो ये भी धरती मां की रक्षा में अहम भूमिका निभाते हैं। कार्यक्रमावधौ प्रधानमंत्री देशस्य 9 कोटि संख्याकेभ्यः कृषकेभ्यः सहायता प्रदानदिशि प्रधानमंत्री किसान इत्याख्यायाः योजनायाः 18,000 कोटि रूप्यक समन्वितस्य राशेः 21तमं देयराशिपुटकं तावत् सम्प्रसारितवान्। एतन्मध्ये प्रधानमंत्री नरेंद्र मोदी कार्यक्रमे जैविक कृषि संबद्धेभ्यः कृषकेभ्यः अपि सम्माननं प्रदत्तवान्। बिहार विधानसभा निर्वाचन परिणामे एनडीए इत्येतस्यै संयुत्यै अवाप्तात् प्रचंड विजयात् पश्चात् सम्प्रति अभिनव प्रशासनस्य संघटनाय सर्वाः सज्जताः जाताः अथ जायमानाः अपि सन्ति। तावदद्य नवप्रशासन संघटनार्थं शपथग्रहण समारोहः पटनानगरस्य ऐतिहासिके गान्धीमैदान इत्याख्ये क्रीडाङ्गणे आयोजितः स्यात्। नीतीशकुमारः आहत्य 10मवारं मुख्यमन्त्रिपदाय शपथवचनं स्वीकुर्यात्। तावदेतस्मिन् शपथग्रहण समारोहे प्रधानमन्त्रिणं नरेंद्र मोदिनं समेत्य एनडीए इत्येतया संयुत्या शासितानां राज्यानां मुख्यमन्त्रिणः, उपमुख्यमन्त्रिणः, भाजपा इत्येतस्य दलस्य राष्ट्रीयाध्यक्षः जेपी नड्डा इत्यसौ अथ अनेक केन्द्रीयमन्त्रिणः च समामन्त्रिताः सन्ति। प्रेसिडेन्शियल रेफरेन्स इत्येतस्यां संवैधानिकप्रक्रियायाम् उच्चतमन्यायालयस्य निर्णयः अद्य नाम प्रख्यापितः भवेत्। राष्ट्रपतिराज्यपालार्थं विधेयकेषु स्वीकृतिसम्बद्धां समयसीमां सुनिश्चेतुं संविधानपीठम् अद्यतनं तावत् एतत् सम्बद्धं निर्णयं श्रावयेत्। पश्चिमबंगाल राज्यस्य 30% संख्याकाः मतदातारः राज्यगत कार्यपालकाधिकारी सूचितः अदृश्याः सूच्यमानाः सन्ति। निर्वाचनायोगेन एतदालक्ष्य चिन्ता अपि प्रकटिता। तावत् भाजपा इत्येतस्य दलस्य आरोपः अस्ति यत् वस्तुतः ममता प्रशासनं तत्र पश्चिमबंगाल राज्ये देशविरोध्यभियानं प्रचालयदस्ति इति। विदेशमन्त्री डॉक्टर एस जयशंकरः रशिया देशस्य प्रवासे अस्ति। तत्र हि असौ येकातेरिन्बर्ग, कजान् इत्येतयोः क्षेत्रयोः भारतस्य महावाणिज्यदूतावासयोः उद्घाटनं विहितवान्। तत्र विदेशमन्त्री डॉक्टर एस जयशंकरः अकथयत् यत् एतयोः महावाणिज्यदूतावासयोः उद्घाटनेन भारत रशिया देशयोः मध्यगताः प्रविधि वैज्ञानिकार्थिक वाणिज्य सहयोगादिविषयाः दृढतराः भविष्यन्ति इति। विदेशमन्त्री डॉक्टर एस जयशंकरः रशिया देशस्य प्रवासावधौ एव ह्यः मॉस्को नगरे महात्मा गान्धी प्रतिमाम् उद्दिश्य श्रद्धाञ्जलिं समर्पयत्। सामाजिकान्तर्जालपटले एक्स इत्यत्र असौ लिखितवान् अपि महात्मा गान्धेः आदर्शाः, शिक्षाः च पूर्वतः अपि अधिकप्रासङ्गिकाः जाताः सन्ति इति। वाणिज्योद्योग मंत्री पीयूष गोयलः सामाजिकान्तर्जालपटले एक्स इत्यत्र अन्ताराष्ट्रिय वाणिज्यमेलकस्य दृश्याङ्कनं संविभाज्य लिखितवान् भारतमण्डपम् इत्यत्रत्यं 44 अन्ताराष्ट्रिय वाणिज्यमेलकं भवतां समेषां स्वागतं करोति। भारतस्य वर्धमानोद्यमशीलता सम्बद्धायाः भावनायाः, अस्माकं स्थानीय वाणिज्य संसारस्य वैश्विकस्तरे जायमानस्य विस्तारस्य आत्मविश्वासस्य च एतद् भव्य प्रदर्शनमस्ति यत् प्रधानमन्त्रिणः नरेंद्र मोदिनः परिवर्तनकारिण्या दृष्ट्या सम्भूतम् इति।
दिल्ल्याः मुख्यमन्त्रिपदासीन रेखा गुप्ता शकूर बस्ती विधानसभा क्षेत्रस्य पश्चिमविहारं सम्प्राप्य ह्यः RBI एन्क्लेव, व्हाइट हाउस, साहिबी नदी इत्यादीनि पञ्चस्थलानि निरीक्षितवती। वस्तुतः मुख्यमन्त्रिपदासीनया रेखा गुप्तावर्यया पश्चिमविहारखण्डार्थं 500 कोटिरूप्यकान्वितानां विकासपरियोजनानाम् अनुमोदनं कृतमस्ति। चान्दनी चौक इत्यस्य सांसदः प्रवीण खण्डेलवालः एतदर्थं कृतज्ञतां प्रकटयन् अवदत् यत् एतासां महत्त्वपूर्णानां परियोजनानाम् अनुमोदनेन न केवलं पश्चिमविहारखण्डस्य परिवर्तनं भविष्यति, प्रत्युत आधुनिकसौविध्यैः अपि एतत् क्षेत्रं सुसमन्वितं भविष्यति इति। 56तमः भारतीय अन्ताराष्ट्रिय चलच्चित्रमहोत्सवः अद्य गोवा राज्ये समारब्धः स्यात्। भारतीय अन्ताराष्ट्रिय चलच्चित्रमहोत्सवः एषः 8 दिवसावधिकः अस्ति इति अवधातव्य तथ्यम्। नाम अद्य प्रभृति एतस्य मासस्य 28 दिनाङ्कं यावत् चलच्चित्रमहोत्सवस्य एतस्य समायोजनं भविष्यति। तावदेतस्मिन् प्रसिद्धे अन्ताराष्ट्रिय चलच्चित्रमहोत्सवे 81 संख्याकानां देशानां भूयोपि 40-अधिक-200 संख्याकानि चलच्चित्राणि प्रदर्शितानि भविष्यन्ति। अत्र प्रथितस्य अभिनेतुः रजनीकान्तस्य विशेषतः सम्माननं भवेत्। समग्रतः चलच्चित्रमहोत्सवः एषः तावत् अनेक विशिष्टायोजनानामपि साक्षित्वं भजिष्यति। कुराकाओ इत्याख्यः देशः जमैकादेशविरुद्धं स्पर्धागतसाम्यं समर्ज्य पदकन्दुकक्रीडायाः फीफा वर्ल्ड कप इत्येतस्य प्रतियोगितायै प्रथमवारं प्रवेशपरां योग्यतां प्राप्तवान्। ज्ञातव्यमस्ति यत् आगामिवर्षे जायमानायाः पदकन्दुकक्रीडायाः फीफा वर्ल्ड कप इत्येतस्यां प्रतियोगितायां प्राप्तप्रवेशस्य कुराकाओ देशस्य जनसंख्या प्रायः 1.5 एव अस्ति। वस्तुतः एतस्यां विश्वप्रसिद्धप्रतियोगितायां प्राप्तप्रवेशः इदानीं यावत् न्यूनतमजनसंख्यायुतः देशः अस्ति कुराकाओ इत्याख्यः। इतः पूर्वं पदकन्दुकक्रीडायाः प्रसिद्धायै प्रतियोगितायै प्रविष्टः न्यूनतमजनसंख्यायुक्तः देशः आइसलैंड इति आसीत्। यदि जनसंख्या 3.5 लक्षमिता आसीत्। तेन च दलेन तदा 18-अधिक-200 अब्दे रशिया देशे समायोजितायां फीफा वर्ल्ड कप इत्येतस्यां प्रतियोगितायां प्रवेशपरा योग्यता अधिगता आसीत्। तावत् आगामि वर्षे पदकन्दुकक्रीडायाः प्रसिद्धायै प्रतियोगितायै 32 देशानाम् अपेक्षया 48 देशाः भागं ग्रहीष्यन्ति इति। आगामि वर्षे जायमानायाः पदकन्दुकक्रीडायाः फीफा वर्ल्ड कप इत्येतस्यै प्रतियोगितायै तावत् स्कॉटलैंड देशः अपि डेन्मार्क देशं पराजित्य 28 वर्षाणां प्रतीक्षायाः पश्चात् स्वस्थानं सुरक्षितवान्। एवमेव ऑस्ट्रिया देशः अपि गतशताब्द्याः 98तमवर्षात् परं प्रथमवारम् एतस्यां प्रतिष्ठितप्रतियोगितायां लब्धप्रवेशः जातः अस्ति। एतेन सह एव एतत् वार्ता संस्करणम् अधुना सम्पद्यते। तावत् पुनरपि वयं वार्ताः आदाय उपस्थास्यामः। तावत् शुभं मङ्गलं च भूयात्।